दशमसर्गः कैकेयी अनुनयः विदर्शिता यदा देवी कुब्जया पापया भृशं तदा शेते स्म सा भूमौ दिग्धविद्धेव किन्नरी निश्चित्य मनसा कृत्यं सा सम्यगिति भामिनी मन्थरायैष नैः सर्वम् आचचक्षे विचक्षणा सा दीना निश्चयं कृत्वा मन्थरा वाक्यमोहिता नागकन्येव निःश्वस्य दीर्घमुष्णं च भामिनी मुहूर्तं चिन्तयामास मार्गमात्मसुखावहम् सा सुहृच्चार्थकामा च तन्निशम्य सुनिश्चयम् बभूव परमप्रीता सिद्धिं प्राप्त्येव मन्थरा अथ सामर्शिता देवी सम्यक् कृत्वा विनिश्चयम् संविवेशा बला भूमौ निवेश्य भ्रुकुटीं मुखे ततश्चित्राणि माल्यानि दिव्यान्याभरणानि च अपविद्धानि कैकेय्या तानि भूमिं प्रपेदिरे तया तान्यपविद्धानि माल्यान्याभरणानि च अशोभयन्त वसुधां नक्षत्राणि यथा नभः क्रोधागारे निपतिता सा बभौ मलिनाम्बरा एकवेणीं दृढं बद्ध्वा गतसत्त्वेव किन्नरी आज्ञाप्य तु महाराजः राघवस्याभिषेचनम् उपस्थानमनुज्ञाप्य प्रविवेश निवेशनम् अध्य रामाभिषेको वै प्रसिद्ध इति जज्ञिवान् प्रियार्हां प्रियमाख्यातुं विवेशान्तःपुरं वशी स कैकेय्या गृहं श्रेष्ठं प्रविवेश महायशाः पाण्डरा भ्रमिवाकाशं राहुयुक्तं निशाकरः शुकबर्हिण संघुष्टं क्रौञ्चहं सरुतायुतं वादित्ररव संघुष्टं कुब्जावामनिकायुतं लतागृहैश्चित्रगृहैः चम्पकाशोकशोभितैः दान्तराजत सौवर्ण वेदिकाभिः समायुतं नित्यपुष्पफलैर्वृक्षैः वापीभिश्चोपशोभितं दान्तराजत सौवर्णैः संवृतं परमासनैः विविधैरन्नपानैश्च भक्ष्यैश्च विविधैरपि उपपन्नं महार्हैश्च भूषणैस्त्रिदिवोपमं तत्प्रविश्य महाराजः स्वमन्तःपुरवृद्धिमत् न ददर्श प्रियां भार्यां कैकेयीं शयनोत्तमे सकामबलसंयुक्तः प्रत्यर्थं मनुजाधिपः अपश्यन् दयितां भार्यां पप्रच्छ विषसाद च न हि तस्य पुरा देवी तां वेलामत्यवर्तत न च राजा गृहं शून्यं प्रविवेश कदाचन ततो गृहगतो राजा कैकेयीं पर्यपृच्छत यथा पुरमविज्ञाय स्वार्थलिप्सुमपण्डितां प्रतिहारी त्वथोवाच संत्रस्ता सुकृताञ्जलिः देवदेवी भृशं क्रुद्धा क्रोधागारमभिद्रुता प्रतिहार्या वच श्रुत्वा राजा परमदुर्मनाः विषसाद पुनर्भूयः लुलितव्याकुलेन्द्रियः तत्र तां पतितां भूमौ शयानाम तथोचितां प्रतप्त इव दुःखेन सोपश्यज्जगतीपतिः सवृद्धस्तरुणीं भार्यां प्राणेभ्योऽपि गरीयसीम् अपापपापसङ्कल्पां ददर्श धरणीतले लतामिव विनिष्कृतां पतितां देवतामिव किन्नरीमिव निर्धूतां
च्युतामप्सरसं यथा मालामिव परिभ्रष्टां हरिणीमिव संयतां करेणुमिव दिग्धेन विद्धा मृगयुना वने महागज इवारण्ये स्नेहात् परिवमर्शतां परिमृश्य च पाणिभ्याम् अभिसंत्रस्तचेतनः कामी कमलपत्राक्षीम् उवाच वनितामिदं नतेहमभिजानामि क्रोधमात्मनि संश्रितं देवि केनाभियुक्तासि केन वासि विमानिता यदिदं मम दुःखाय शेषे कल्याणि पांसुषु भूमौ शेषे किमर्थं त्वं मयि कल्याणि जीवति भूतोपहत चित्तेव मम चित्त प्रमाथिनी सन्ति मे कुशला वैद्यास्तु अभितुष्टाश्च सर्वशः सुखितां त्वां करिष्यन्ति व्याधिमाचक्ष्वभामिनी कस्य वा ते प्रियं कार्यं केन वा विप्रियं कृतं कप्रियं लभतामध्य को वासु महदप्रियं मारोदीर्माचकार्षीस्त्वं देवि संपरिशोषणम् अवध्यो वध्यतां को वा वध्यः को वा विमुच्यतां दरिद्रः को भवत्वाढ्यः द्रव्यवान् वाप्य किञ्चनः अहं चैव मदीयाश्च सर्वे तव वशानुगाः न ते कञ्चिदभिप्रायं व्याहन्तुमहमुत्सहे आत्मनो जीवितेनापि ब्रूहि यन्मनसेच्छसि बलमात्मनि जानन्ति न मां शङ्कितुमर्हसि करिष्यामि तव प्रीतिं सुकृतेनापि ते शपे यावदा वर्तते चक्रं तावतीमेव सुन्दरा प्राचीना सिन्धुसौवीराः सौराष्ट्रा दक्षिणापथाः वङ्गाङ्गमगधा मत्स्याः समृद्धा काशिकोसलाः तत्र जातं बहुद्रव्यं धनधान्यमजाविकं ततो वृणीष्व कैकेयी यद्यत्त्वं मनसेच्छसि किमायासेन ते भीरु उत्तिष्ठोत्तिष्ठशोभने तत्त्वं मे ब्रूहि कैकेयी यतस्ते भयमागतम् तत्ते व्यपनयिष्यामि निहारमिव रश्मिवान् ततोक्था सा समाश्वस्था वक्तुकामा तदप्रियं परिपीडयितुं भूयः भर्तारमुपचक्रमे इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां अयोध्याकाण्डे कैकेयनुनयो नाम दशमः सर्गः।